च नमो बिलबिने च कवचिने च नमो वरमिणे च वरूणिने च नमः दुताय च सुदसेनाय च नमो द्वन्द्वभ्याय च हरण्याय च नमो त्रिनवे च मनसाय च नमो निखङ्गे बुद्धिमते च नमो कवे च युधिने च नमः स्वाहाय च नमः पद्याय च पद्याय च नमः कार्याय च देव्याय च नमः कुल्याय च भद्राय च नमो नादेयाय च वैकुण्ठाय च नमः गोप्याय च पट्याय च नमो वेद्याय च दव्याय च नमो मेघ्याय च विद्याय च नमो भद्राय च भद्राय च नमो वाद्याय च लेखाय च नमो वासव्याय च वासुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः संभवे च वसुपतये च नमो उग्राय च भीमाय च नमो ग्रेवधाय च धूरेवधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेतेभ्यो नमस्काराय